एकोनविंशोऽध्यायः सौतिरुवाच मालावते धनं दत्त्वा ब्राह्मणेभ्य प्रहर्षिता चकार विविधं वेषं स्वात्मन स्वामिन कृते भर्तृश्चकार शुश्रूषां पूजां च समयोचिताम् तेन सार्धं सुरसिका रेमे सा सुचिरं मुदा महापुरुषस्तोत्रं च पूजां च कवचं मणुं विस्मृतं बोधयामास स्वयं रहसि सुव्रता पुरा दत्तं वसिष्ठेन स्तोत्रपूजादिकं हरेः गन्धर्वाय च मालत्यै मन्त्रमेकं च पुष्करे विस्मृतं स्तोत्रकवचं वसिष्ठश्च कृपानिधिः गन्धर्वराजं रहसि बोधयामास शूलिनः एवं चकार राज्यं च कुबेरभवनोपमे आश्रमे परमानन्दो गन्धर्वो बान्धवैः सह यता तथा गताभिश्च स्त्रीभिरन्याभिरेव च आगत्य ताभिः स्वस्वामी सम्प्राप्तपरया मुदा शौनक उवाच किं स्तोत्रं कवचं विष्णोर्मन्त्रपूजाविधिपुरा दत्तो विशिष्टस्ताभ्यां च तं भवान् वक्तुमर्हति द्वादशाक्षरमन्त्रं च शूलिनकवचादिकं दत्तं गन्धर्वराजाय वसिष्ठेन च किं पुरा तदपि ब्रूहि हि सौते श्रोतुं कौतूहलं मम शङ्करस्तोत्रकवचं मन्त्रं दुर्गतिनाशनं सौतिरुवाच तुष्टावयेन स्तोत्रेण मालति परमेश्वरं तदेव स्तोत्रं दत्तं च मन्त्रं च कवचं शृणु ॐ नमो भगवते रासमण्डलेशाय स्वाहा इमं मन्त्रं कल्पतरुं प्रदधो षोडशाक्षरम् पुरा दत्तं कुमाराय ब्रह्मणा पुष्करे हरेः पुरा दत्तं च कृष्णेन गोलोके शङ्कराय च ध्यानं च विष्णोर्वेदोक्तं शाश्वतं सर्वदुर्लभं मूलेन सर्वं देयं च नैवेद्यादिकमुत्तमम् अतीव गुप्तकवचम् पितुर्वक्त्रान् मया श्रुतम् पित्रे दत्तं पुरा विप्र गङ्गायां शूलिना ध्रुवम् शूलिने ब्रह्मणे दत्तं गोलोके रासमण्डले धर्माय गोपी कान्तेन कृपया परमाद्भुतम् ब्रह्मोवाच राधाकान्त महाभाग
కవచం యత్ ప్రకాశితం బ్రహ్మాండ పావనం నామ కృపయా కథయ ప్రభో మా మహేశం చ ధర్మం చ భక్తం చ భక్తవత్సల త్వత్ప్రసాదేన పుత్రేభ్యో దాస్యామి భక్తి సంయుతః శ్రీకృష్ణ ఉవాచ శృణు వక్ష్యామి బ్రహ్మేశ ధర్మేదం కవచం పరం అహం దాస్యామి యుష్మభ్యం గోపనీయం సుదుర్లభం యస్మై కస్మై న దాతవ్యం ప్రాణతుల్యం మమైవ హి యత్తేజో మమ దేహేస్తి తత్తేజ కవచేపి చ కురు సృష్టిమిమం ధృత్వా దాతాత్రి జగతాంభవ సంహర్తా భవ హే శంభో మమ తుల్యో భవే భవ హే ధర్మ త్వమిమం ధృత్వా భవ సాక్షీ చ కర్మణా తపసాం ఫలదాతారో యోయం భవత మద్వరాత్ బ్రహ్మాండ పావనస్యాస్య కవచస్య హరి స్వయం ఋషిశ్చందశ్చ గాయత్రీ దేవోహం జగదీశ్వరః ధర్మార్థకామమోక్షేషు వినియోగ ప్రకీర్తితః త్రిలక్షవార పఠనాత్ సిద్ధిదం కవచం విధే యో భవేత్ సిద్ధ కవచో మమ తుల్యో భవేచ్ చ సః తేజసా సిద్ధి యోగేన జ్ఞానేన విక్రమేణ చ ప్రణవో మే శిరః పాతు నమో రామేశ్వరాయ చ బాలం పాయాన్నేత్రయుగ్మం నమో రాధేశ్వరాయ చ కృష్ణ పాయాచ్చ్రోత్రయుగ్మం హే హరే ప్రాణమివ చ జిహ్వికాం వహ్ని జాయాతు కృష్ణాయేతి చ సర్వతః శ్రీకృష్ణాయ స్వాహేతి చ కంఠం పాతు షట్క్షరః శ్రీకృష్ణాయ స్వాహేతి చ కంఠం పాతు షడక్షరః ప్రేమ కృష్ణాయ నమో వక్త్రం క్లీం పూర్వశ్చ భుజద్వయం నమో గోపాంగనేశాయ స్కందావష్టక్షరోవతు దంత పంక్తి మోష్టయుగ్మం నమో గోపేశ్వరాయ చ ఓం నమో భగవతే రాస మండలేశాయ స్వాహా స్వయం వక్షస్థలం పాతు మంత్రోయం షోడశాక్షరః ఐం కృష్ణాయ స్వాహేతి చ కర్ణయుగ్మం సదావతు ఓం విష్ణవే స్వాహేతి చ కపోలం సవర్తోవతు ఓం హరయే నమ ఇతి పృష్టం పాదం సదావతు ఓం గోవర్ధన ధారిణే స్వాహా సర్వ శరీరకం ప్రాచ్యాం మాం పాతు శ్రీకృష్ణ ఆగ్నేయాం పాతు మాధవః దక్షిణే పాతు గోపేశో నైరుత్యాం నంద
नन्दनन्दनः वारुण्यां पातु गोविन्द वायव्यां राधिकेश्वरः उत्तरे पातु राशेश ऐशान्यामच्युत स्वयम् सततं सर्वतः पातु परो नारायण स्वयम् इति ते कथितं ब्रह्मन् कवचं परमद्भुतम् मम जीवन तुल्यं च युष्मभ्यं दत्तमेव च अश्वमेध सहस्राणि वाजपेय शतानि च कलां नार्हन्ति तान्येव कवचस्यैव धारणात् गुरोमभ्यर्च्य विधिवत् वस्त्रालङ्कारचन्दनैः स्नात्वा तं च नमस्कृत्य कवचं धारयेत् सुधीः कवचस्य प्रसादेन जीवन्मुक्तो भविन्नरः यदि स्यात् सिद्धकवचो विष्णुरेव भवेद्विज सौतिरुवाच शिवस्य कवचं स्तोत्रं श्रूयतामिति शौनक वसिष्ठेन च यद्दत्तं गन्धर्वाय च यो मनुः ॐ नमो भगवते शिवाय स्वाहेति च मनुः दत्तो वसिष्ठेन पुरा पुष्करे कृपया विभो अयं मन्त्रो रावणाय प्रदत्तो ब्रह्मणा पुरा स्वयं शम्भुश्च बाणाय तथा दुर्वाससे पुरा मूलेन सर्वं देयं च नैवेद्याधिकमुत्तमं ध्यायेन्नित्यादिकं ध्यानं वेदोक्तं सर्वसम्मतम् ॐ नमो महादेवाय बाणासुर उवाच महेश्वर महाभाग कवचं यत्प्रकाशितं संसार पावनं नाम कृपया कथय प्रभो महेश्वर उवाच शृणु वक्ष्यामि हे वत्स कवचं परमद्भुतम् अहं तुभ्यं प्रदास्यामि गोपनीयं सुदुर्लभं पुरा दुर्वाससे दत्तं त्रैलोक्ये विजयाय च ममैवेदं च कवचं भक्त्या यो धारयेत् सुधीः नेतुं शक्नोति त्रैलोक्यं भगवन्नवलीलया संसारपावनस्यास्य कवचस्य प्रजापतिः ऋषिश्चन्दश्च गायत्री देवोऽहं च महेश्वरः धर्मार्थकाममोक्षेषु विनियोगप्रकीर्तितः पञ्चलक्षजपेनैव सिद्धिदं कवचं भवेत् यो भवेत् सिद्धकवचो मम तुल्यो भवेद्भुवि तेजसा सिद्धियोगेन तपसा विक्रमेण च शम्भुर्मे मस्तकं पातु मुखं पातु महेश्वरः दन्तपक्तिं नीलकण्ठोऽभ्यधरोष्ठं हर स्वयं
कण्ठं पातु चन्द्रचूडः स्कन्धो वृषभवाहनः वक्षस्थलं नीलकण्ठः पातु पृष्ठं दिगम्बरः सर्वाङ्गं पातु विश्वेशः सर्वधिक्षु च सर्वदा स्वप्ने जागरणे चैव स्थाणुर्मे पातु सन्ततम् इति मे कथितं बाण कवचं परमद्भुतम् यस्मै कस्मै न दातव्यं गोपनीयं प्रयत्नतः यत्फलं सर्वतीर्थानां स्नानेन लभते नरः तत्फलं लभते नूनं कवचस्यैव धारणात् इदं कवचमज्ञात्वा भजेन्मां यः सुमन्दधीः शतलक्षप्रजप्तोऽपि न मन्त्रसिद्धिदायकः सौतिरुवच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराज कल्पतरोर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदा तपोरूपं तपोबीजं तपोधनधनं वरम् वरं वरेण्यं वरदमीढ्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामय सागरम् हिमचन्दन कुन्देन्दु कुमोदाम्भोज सन्निभम् ब्रह्मज्योतिस्वरूपं च भक्तानुग्रह विग्रहम् विषयाणां विभेदेन बिभ्रतं बहुरूपकम् जलरूपमग्निरूपम् आकाशरूपमीश्वरम् वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनस्वपदं दातुम् समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकातरं वेदानाशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशानम् अहो वाङ्मनसोपरम् व्याघ्रचर्माम्बरधरं वृषभस्तं दिगम्बरं त्रिशूलपट्टिशधरं सस्मितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणसु संयतः प्राणमच्चङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिन परमद्भुतम् इदं स्तोत्रं महापुण्यम्
पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुम्। गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम्। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाध्रुवम्। भ्रष्टराज्यो लभेद् राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेत् भ्रष्टधनोधनम्। यक्ष्मग्रस्तो वर्षमेकं नास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगाच्चडङ्करस्य प्रसादतः। निश्चितं मुच्यते रोगाच्चङ्करस्य प्रसादतः। यशृणोति सदा भक्त्या स्तवराजमिमं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद् बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतो ते भक्त्या च मासमेकं शृणोति यः अभार्या लभते भार्यां सुविनीतां सधीवराम्। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरोपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभाम्। नानाप्रकारधर्मं च याच्यन्ते शङ्करालयम्। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करम्। यशृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। इति श्रीब्रह्मवैवर्ते महापुराणे ब्रह्मखण्डे सौतिशौनकसंवादे विष्णुशङ्करस्तोत्रकथनं नामैकोनविंशोऽध्यायः।